नागपद्मिनी सेवितम्। हे शिवापति पार्वती पति त्राहि मां भवसागरम्। हे शिवापति पार्वती पति त्राहि मां भवसागरम्। हे शिवापति पार्वती पति त्राहि मां भवसागरम्। वह्नि कर्पूर रूप भास्कर पादनुपुर गर्जितं चन्द्र भास्कर कान्ति भास्कर कर्म केसर सूजितं भूत खेचर सिंह शार्दूल प्रेत भूषण भूषितं। हे शिवापति पार्वती पति त्राहि मां भवसागरम्। हे शिवापति पार्वती पति त्राहि मां भवसागरम्। हे शिवापति पार्वती पति त्राहि मां भवसागरम्। पद्मलोचन नन्दी वाहन शेषभूषण भूषितं भस्मलेपन चर्म धारण सृष्टि धारण प्रचितं पञ्च आनन काम मर्दन जोग साधन साधितं। हे शिवापति पार्वती पति त्राहि मां भवसागरम्। हे शिवापति पार्वती पति त्राहि मां भवसागरम्। हे शिवापति पार्वती पति त्राहि मां भवसागरम्। देव किन्नर देव गोचर भूधराधर भूषितम् आदिगोचर जानकी वर मन्त्र साधन साधितं त्राहि मां शिव त्राहि मां शिव त्राहि मां हर भाषितं। हे शिवापति पार्वती पति त्राहि मां भवसागरम्। हे शिवापति पार्वती पति त्राहि मां भवसागरम्। हे शिवापति पार्वती पति त्राहि मां भवसागरम्। नमः शिवाय महारुद्राय शम्भ सदाशिवाय तव भयचरणारविन्द जुगळे ध्यानेन ध्यान पुष्पाञ्जलि समर्पयामि नमस्करोमि। नमो नमः। श्री शम्भ सदाशिवंग विद्यार्थे सर्वे बोल आनंद कुमार हरि बोल। हरि बोल। ଟିକେ ତିନି ଥର ହଉ କି ପାଞ୍ଚ ଥର ହଉ ଟିକେ ପ୍ରଦକ୍ଷିଣ କରିଦେବ। ଦୀପ ହିଁ ଲଗେଇଛି। ଲାଗିଛି ତ ସମସ୍ତଙ୍କର, ଆଉ ଜାଣେ। ସବୁ ଆଉ ତା ଦେହରେ ଲଗେଇଲେ କାହିଁ କୋଉଠି ଚିଆଁ ଫିଆଁ ଲାଗିବ ସେ ସବୁ। प्रभुमीशमनीशम शेषगुणं गुणहीनमहीशगणाभरणं रणनिर्जितदुर्जितदैत्यपुरं प्रणमामि शिवं शिवकल्पतरुं प्रणमामि शिवं शिवकल्पतरुं प्रणमामि शिवं शिवकल्पतरुं। गिरिराजसमन्वित वामतनु तनु निन्दित राजित कोटि विधुं विधुखण्ड विमण्डित भालतटं प्रणमामि शिवं शिव कल्पतरुं प्रणमामि शिवं शिव प्रणमामि शिवं शिव कल्पतरुं। ससलाञ्चित କେତେ ଜଣ ହେଲା? रञ्जित सन्मुकुटं कटिलम्बित सुन्दर କେତେ ରାଉଣ୍ଡ ହେଲା? ଫେସଲ? शैवणिनीकृत जूटपटं प्रणमामि शिवं शिव कल्पतरुं। नमः शिवाय महारुद्राय शम्भ सदाशिवाय गङ्गाधराय उमानाथाय नमो नमः। ନାନା କାକର ଯିବାକୁ ଦିଅ। हर हर शिव शम्भो। ନାନା କାକର ଯିବାକୁ ଦିଅ।